दशकं 55 कालीयमर्दनम्। अथ वारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् द्रुतमारिततीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा ह्रदवारिणि दूरतरं न्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षुभितभ्रमितोदरवारिणिनादभरैः उदकात् उदकात् गुदगाधिपतिस्त्वदुपान्तम् अशान्तरुषान्तमनाः पणशृङ्गसहस्रविनिस्रमरज्वलदग्निकणोग्रविशाम्बुधरं पुरतः पणिनं समलोकयता बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविश्वसनोष्मभरस्य परिदर्श्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमताकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवात् उदगम्यतः सजुषा भवता अधिरुह्य ततः फणिराजपणान् ननृते भवता मृदपादरुचा कलशिञ्जितनूपुरमञ्जुमिलत् करकङ्कणसङ्कुलसङ्क्वनितं जहृषु पशुपास्तुतुषुर्मुनयो ववृषु कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि स मां त्वमदान्तगदा श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।